नमस्कार मित्राणि, शुभसन्ध्या। सम्प्रति वयं पाठशालाविधिसम्पर्के चर्चां कुर्मः एव। इतः पूर्वं वयं व्याख्यानविधिः भवतु अथवा तद् प्रत्यक्ष, परोक्ष, आरोह, अवरोह एतेषु विधि अथवा पद्धतिसम्पर्के अस्माकं चर्चा अभवत् एव। सम्प्रति वयं पाठशालाविधिः इत्युक्ते किम्? अत्र के दोषाः सन्ति, अत्र के गुणाः सन्ति, अत्र पाठशालाविधिः इत्युक्ते किं भवति, एतस्य उद्देश्यं किम् अस्ति, एतेषु सर्वेषु विषयेषु सम्प्रति वयं चर्चां कुर्मः एव। तावत्पर्यन्तं यदि अत्र भवन्तः सर्वे नूतनाः सन्ति, ये केऽपि नूतनाः सन्ति ते चैनल् सब्स्क्रैब् कर्तुम् अर्हन्ति। पुनश्च संस्कृतशिक्षकनियुक्तिसम्पर्के यदि भवन्तः सूचनाः प्राप्तुम् इच्छन्ति तर्हि भवन्तः तत्र इन्स्टाग्राम् मध्ये मां फालो कुर्वन्तु। पुनश्च तद् एतस्य विषयस्य PDF प्राप्तुं भवन्तः टेलिग्राम् मध्ये यथासम्भवं यथाशीघ्रं प्रविशन्तु एव। तर्हि आरम्भं कुर्मः। पश्यन्तु, एकवारम् एतत् चित्रं पश्यन्तु। चित्रे किम् अस्ति एकवारं पश्यन्तु। चित्रे एकः आचार्यः भवति, अन्ये सर्वे अत्र छात्राः उपविष्टाः सन्ति एव। अपरमेकमपि चित्रं पश्यतु, अत्रापि एकः अपि ऋषिः उपविशति, अन्ये सर्वे छात्राः अग्रे उपविश्य पठन्तः सन्ति। एतत् दृष्ट्वा भवन्तः अवगच्छन्ति यत् एतत् किं भवति, बहु प्राचीनविधिः अस्ति इति। इदानीम् आगच्छतु, मुख्यविषयं पश्यामः। यदि वयं समाजे अथवा समग्रसंसारे संस्कृतं पाठयामः तदर्थं किं भवति, अस्माकं विधया किं भागद्वयं भवति। अस्माकं विधीनां भागद्वयं भवति। एकं भवति किं, पारम्परिकशिक्षणपद्धतिः, अन्यम् एकमस्ति आधुनिकशिक्षणपद्धतिः। पारम्परिकशिक्षणपद्धतिः पुनश्च आधुनिकशिक्षणपद्धतिः, एतयोः मध्ये बहु प्रभेदः भवति। पारम्परिकशिक्षणपद्धतिः यथा आसीत् तथा आधुनिकशिक्षणपद्धतिः नास्ति एव। पूर्वमेव छात्रः गुरुकुलं प्रति गत्वा तत्र भिन्नभिन्नविषये अर्थात् 64 कलासु अपि तेषाम् अध्ययनं प्रचलन् आसीत्। किन्तु इदानीं किं भवति, वयं विद्यालयं प्रति गच्छामः, तत्र निर्दिष्टाः विषयाः सन्ति, अस्माकं तेषु विषयेषु रुचिः भवतु अथवा न भवतु तथैव वयं पठामः। अतः पश्यामः, अत्र पारम्परिकशिक्षणपद्धतिमध्ये के विधयः आगच्छन्ति, आधुनिकशिक्षणपद्धतिमध्ये के विधयः आगच्छन्ति। यथा पारम्परिकशिक्षणपद्धतिमध्ये पश्यन्तु, विद्यालयपद्धतिः इति एकः अस्ति। विद्यालयपद्धतिः इत्युक्ते पाठशालापद्धतिः। अत्र विद्यालयः इति अभवत्, वास्तविकरूपेण तत् किम् अस्ति, पाठशालापद्धतिः इति। व्याकरण अनुवादपद्धतिः, पाठ्यपुस्तकपद्धतिः, एतः तिस्रः किं भवन्ति वास्तविकरूपेण, अथवा एतेन सह बहवः सन्ति, एताभिः सह बहवः सन्ति खलु अस्माकं पारम्परिकपद्धतिः अथवा पारम्परिकशिक्षणपद्धतिषु आगच्छन्ति एव। आधुनिकशिक्षणपद्धतिमध्ये किं भवति, सम्भाषणपद्धतिः भवतु, इत्युक्ते कथोपकथनपद्धतिः, अथवा प्रत्यक्षपद्धतिः भवति अथवा संयुक्तपद्धतिः, एते सर्वे अथवा एताः सर्वाः पद्धतयः अस्माकं किं भवन्ति नाम आधुनिकशिक्षणपद्धतिमध्ये आगच्छन्ति। कदाचित् प्रश्नः भवितुम् अर्हति एव, तद् निम्नलिखितेषु का एका किं भवति अस्माकं पारम्परिकशिक्षणपद्धतिः, तदर्थम् अस्माकं स्मरणे स्थापनीयं पाठशालाविधिः भवतु, व्याकरणानुवादविधिः भवतु अथवा पाठ्यपुस्तकपद्धतिः। एताः सर्वाः किं भवन्ति, वास्तविकरूपेण पारम्परिकशिक्षणपद्धतेः एव अन्तर्भुक्ताः भवन्ति। तद्वदेव आधुनिकशिक्षापद्धत्याः के विधयः अथवा पद्धतयः सन्ति इत्युक्ते, प्रारम्भिकसमये सम्भाषणपद्धतिः इत्युक्ते कथोपकथनपद्धतिः, प्रत्यक्षविधिः पुनश्च संयुक्तविधिः। एवं प्रकारेण अत्रापि काश्चन विधयः वर्तन्ते एव। इदानीं पाठशालाविधिः इत्युक्ते किम् अस्ति, एतदेकवारम् अस्माभिः द्रष्टव्यः एव। एषा प्राचीनसंस्कृत अध्यापनविधिः। अत्र संशयः नास्ति यद् पाठशालाविधिः इत्युक्ते किं भवति, एषा प्राचीनकाले गुरुकुलात् एव एषा पद्धतिः प्रयुक्ता भवति। अतः प्राचीनसंस्कृत अध्यापनविधिः भवति एषा। परवर्ती समये वदति एतस्य पर्यवाची शब्दः इत्युक्ते प्रतिशब्दः इति भवान् वक्तुमपि शक्नोति एव। गुरुकुलविधिः, पण्डितविधिः पुनश्च व्याकरणविधिः इति अपि प्रसिद्धः भवति। एषा पद्धतिः पाठशालापद्धतिः केवलं किं पाठशालापद्धतिः इति न भवति, एतस्य अपरनाम अपि भवति। यथा गुरुकुलपद्धतिः, यथा गुरुकुलेषु चलति। भवन्तः यदि वैदिकगुरुकुलान् गच्छन्ति तत्र एतादृशी इदानीमपि किं पद्धतिः प्रचलति एव। पण्डितपद्धतिः, पण्डितः इत्युक्ते शिक्षकः। अत्र पण्डितः इति शब्दस्य अर्थः एतत् नास्ति यत् ब्राह्मणः इति। पण्डितः इति शब्दस्य अत्र अर्थः भवति शिक्षकः एव। पुनश्च व्याकरणविधिः। अतः एवं प्रकारेण एतस्याः प्रायः तिस्रः नाम किं भवति, प्रतिशब्द अथवा पर्यायवाची शब्दरूपेण भवति एव। भारतीयशिक्षणव्यवस्थायाः प्रतिनिधिरूपेण विधिरूपेण एतदपि मन्यते। एतत् किम् अस्ति, प्राचीनभारतीयशिक्षाव्यवस्था यदस्माकं गुरुकुलशिक्षाव्यवस्था आसीत् तत्र प्रतिनिधिरूपेण, प्रतिनिधि इत्युक्ते अत्र मुख्य
यदि समग्र भारतवर्षे प्राचीनगुरुकुलेषु यदि कया पद्धत्या शिक्षणं प्रचलन् आसीत् इत्युक्ते सा पद्धतिः भवति अस्माकं पाठशाला पद्धतिः। पाठशालापद्धतिद्वारा एव समग्रविश्वे इत्युक्ते समग्रभारते यत्र कुत्रापि छात्राः गुरुकुलेषु स्थित्वा पठन्तः आसन् ते सर्वे छात्राः अत्र पाठशालापद्धतिद्वारा एव पठन्तः आसन्। अन्यपद्धतेः तथा प्रयोगः अथवा तथा प्रवेशः अपि न भवति स्म। एतस्य पद्धत्यां आचार्यः पूर्वरूपम् अन्तेवासिनः शिष्यः उत्तररूपं स्वीक्रियते। यथा मया चित्रे अपि प्रदर्शितम् एतत् पश्यन्तु। आचार्यः किं भवति पूर्वम् इत्युक्ते पूर्वं मुखं कृत्वा उपविशति यत् तद् पूर्वरूपम् इति भवन्तः अपि चिन्तयितुम् अर्हन्ति। तद् वास्तविकं प्रामाणिकम् अर्थं तद् न भवति। शिक्षकः पूर्वं प्रति मुखं कृत्वा इत्युक्ते छात्राणां प्रति मुखं कृत्वा उपविशति। छात्राः शिक्षकस्य पुरतः सन्ति, स्थित्वा किं कुर्वन्ति, पठन्तः सन्ति। अतः छात्राः किं भवन्ति अत्र अन्तेवासिनः इत्युक्ते किं भवति उत्तररूप। पूर्वरूपं किं भवति, पूर्वरूपः भवति, क्षम्यतां, पूर्वरूपः भवति, यत्र आचार्यः भवति पूर्वरूपः, अन्तेवासिनः भवन्ति उत्तररूपः। अन्तेवासिनः इत्युक्ते शिष्याः भवन्ति उत्तररूपः एव। एतदनुसारं शिक्षा सन्धिवाक्सन्धानरूपेण स्वीक्रियते। अस्माकं किं भवति पाठशालापद्धतिमध्ये किं भवति, शिक्षा सन्धि वाक् सन्धानरूपेण एव ग्रहणं भवति एव। एषा पद्धति विद्यालयेषु, आश्रमेषु, मठेषु, विश्वविद्यालयेषु च प्रयुक्ता आसीत्। एतस्याः पद्धत्याः प्रयोगः कुत्र कुत्र आसीत् इत्युक्ते केषुचित् विद्यालयेषु, विद्यालय इत्युक्ते पाठशाला इत्युक्ते यद् वैदिकगुरुकुलानि सन्ति तत्र एव। अत्र यत्र अहं निवसामि तत्रापि वैदिकगुरुकुलद्वयम् अस्ति। एकं वैदिकगुरुकुलम् अस्ति, अपरम् एकं वैदिकपाठशाला अस्ति। तत्र अहं यदा गच्छामि तत्र प्रत्यक्षपद्धतेः प्रयोगः न भवति, अनुवादपद्धतेः प्रयोगः न भवति। तत्र केवलं पाठशालापद्धतिः। शिक्षकः गानं करोति, तस्य पुरतः स्थित्वा छात्राः गानं कुर्वन्ति। तदपि किं भवति पाठशालापद्धतिः। पाठशालासु, आश्रमेषु, मठेषु, केषुचित् विश्वविद्यालयेषु अपि प्रमुखरूपेण तत् किं भवति प्रयुक्तः भवति एव। अतः वक्तुं शक्नुमः पाठशालाविधिद्वारा किं पाठशालापद्धतेः प्रयोगः कुत्र कुत्र आसीत् न, विद्यालयः, आश्रम, मठेषु, विश्वविद्यालयेषु एव एतस्य प्रयोगः आसीत् एव। एतत् इदानीं ज्ञातवन्तः पाठशालाविधिः इत्युक्ते किं। सम्प्रति पश्यन्तु पाठशालापद्धतेः उद्देश्यं किम् अस्ति। अत्र विद्यालय इति अभवत् एव पाठशालास्थाने। अस्तु पश्यन्तु किं वदति, भारतीयसंस्कृतेः परिरक्षणं, क्षम्यतां, पाठशालापद्धतिद्वारा किं भवति भारतीयसंस्कृतेः रक्षणं भवति। संस्कृतेः इति स्थाने संस्कृते केवलम् अभवत् एव, टैपिङ्ग् मिस्टेक् केषुचित् स्थानेषु वर्तते एव। किं वदति भारतीयसंस्कृतेः रक्षणम् इति तत्र पाठशालापद्धतिद्वारा एव सम्भवति। पाठशालापद्धतिमध्ये सः भिन्नं विषये चिन्तयितुं समयं न प्राप्नोति। अतः पाठशालापद्धतिमध्ये भारतीयसंस्कृतेः रक्षणार्थं समयः लभ्यते। तथा अनुवादपद्धतिमध्ये न लभ्यते। अनुवादपद्धतिमध्ये अन्यभाषाद्वारा भवति, अतः अन्यभाषया अथवा अन्यसंस्कृतेः रक्षणार्थमेव चिन्तनम् आगच्छति। किन्तु पाठशालापद्धतिद्वारा भारतीयसंस्कृतेः रक्षणार्थमेव चिन्तनम् आगच्छति। संस्कृतशास्त्राणां गभीर अध्ययनं द्वितीयं विषयमस्ति किं पाठशालापद्धतिमध्ये तु वयं दृष्टवन्तः एव। अत्र शिक्षकः उपविशति, छात्रान् पाठयति। अतः अत्र संस्कृतशास्त्राणां गभीर अध्ययनम् इति एव अस्माकं किं भवति अपरमेकम् उद्देश्यं भवति। ये छात्राः अपि पठन्तः सन्ति, यत्किमपि ते पठन्तः सन्ति भवन्तु, किन्तु तेषां शास्त्राणां तेषां गभीरज्ञानं भवतु इत्यपि अस्माकम् एकम् अपरं लक्ष्यं भवति। स्मरणशक्तेः वर्धनम्। अत्र पाठशालापद्धतिमध्ये किं भवति केवलं श्रवणं पुनश्च मननं, तत्र न लेखनीयं। पाठशालापद्धतिमध्ये भवन्तः यदि गुरुकुलेषु गच्छन्ति तत्र लेखनकार्यम् एव न भवति। अहं कदाचित् केषुचित् शिक्षकाणामपि प्रकोष्ठमिव गतवान्, किन्तु तत्र एकः अपि कृष्णफलकः न भवति। तस्य कारणं किम् अस्ति इत्युक्ते तत्र कारणं भवति ते तद् विषयं किं कुर्वन्ति केवलं स्मरणे स्थापयन्ति, रटनं कृत्वा स्थापयन्ति। अतः स्मरणशक्तेः वर्धनम् इति भवति। द्वितीयम् आत्मसंयमः, मौलिकचिन्तनं, तर्कशक्ति इत्यादीनां गुणानां वर्धनं। परवर्तिसमये किं वदति आत्मसंयमः द्वितीयं गुणं भवति। आत्मसंयमः भवति छात्रः, मौलिकचिन्तनमपि तस्य वर्धनं भवति, तर्कशक्तेः अपि वर्धनं भवति, इत्यादि गुणानामपि तस्य वर्धनं भवति एव। तर्कं कर्तुं समर्थः भवति पाठशालाविधिद्वारा, मौलिकचिन्तनमपि कर्तुम् अर्हति, आदर्शपण्डितानां निर्माणं भवति,
तर्कमध्ये यथा भवन्तः पश्यन्ति इदानीमपि केषुचित् विद्यालयेषु अहं दृष्टवान् तत्र शिक्षकाः उत्तमगुणाः सन्ति एव तस्य विरोधम् अहं न करोमि। इदानीमपि विद्यालयेषु किं कुर्वन्ति, यद् धोती भवति तद् धोती एव धारयित्वा गच्छन्ति। ब्लाक् पेण्ट् अथवा वैट् शार्ट् परिधाय न गच्छन्ति, धोती परिधानं कृत्वा गच्छन्ति। यथा तद् किं भवति, उत्तमं भवति। तत्रापि एकः दुर्गुणः किं भवति, ते इदानीमपि छात्रान् धातुरूपरटनार्थमेव ताडनं कुर्वन्ति। अतः ये केपि गुरुकुलेषु पठन्ति ते अपि अग्रे अपि गत्वा गुरुकुलेषु एव शिक्षकरूपेण नियुक्ताः भवन्ति, अथवा आदर्शपण्डितानामपि तेन निर्माणं भवति। स्वाध्यायं प्रति अभिरुचि उत्पादनम्। अत्र किं भवति, शिक्षकः एव कक्षायां पाठयित्वा गतवान्, तदेव स्मरणे स्थापनीयम् इति अस्ति। पाठशालापद्धतिमध्ये तथैव भवति। यदा शिक्षकः पाठयति, मन्त्राणाम् उच्चारणम् अभ्यासं कारयति, द्वितीयदिवसे एकस्य मन्त्रस्य अथवा मन्त्रद्वयोः एव उच्चारणं करणीयं भवति। यः न कर्तुं शक्नोति सः दण्डनीयः भवति। अतः अत्र किं भवति, स्वाध्यायं प्रति स्वयम् अध्ययनं कर्तुं सः अधिकम् इच्छति, तस्य रुचि, शास्त्रार्थमपि प्रशिक्षणम् अपि लभ्यते। कश्चन छात्रः एतत् सर्वं मुखस्थं कृतवान्, तत्र सः उदाहरणादिकमपि न दृष्टवान्, अतः सः किं भवति, शास्त्रार्थमपि कर्तुम् अर्हति। यस्य शास्त्रेषु निपुणता भवति सः एव शास्त्रार्थं कर्तुम् अर्हति। अर्थात् पाठशालापद्धतिद्वारा किं भवति, छात्राः शास्त्रार्थमपि कर्तुमपि किं समर्थाः भवन्ति एव। परवर्ती विषयः अस्ति पाठशालापद्धतेः दोषाः। क्षम्यताम्, एकं क्षणमेकम्। अत्र पद्धत्यां के गुणाः सन्ति तदत्र अहं विस्मृतवान्, अतः अत्र संक्षेपेण एव वदामि एव। यथा अत्र प्रथमं गुणं किं भवति, अत्र प्रथमगुणे आगच्छति एव गुरुशिष्योः मध्ये सम्यक् सम्पर्कः भवति। अत्र बहवः, यथा इदानीं किं भवति, बहवः गुरवः भवन्ति, अतः गुरुशिष्यमध्ये मध्ये तथा सम्पर्कः न भवति। किन्तु पाठशालापद्धतिमध्ये किं भवति, गुरुशिष्योः मध्ये सम्यक् सम्पर्कः भवति। एकः एषः उत्तमगुणः इति वक्तुं शक्नुमः एव। द्वितीयविषये परवर्ती बिन्दुः अस्ति स्मृतिशक्ति अपि किं भवति, विकसिता अपि भवति। द्वितीयबिन्दुः भवति अस्माकं स्मृतिशक्ति। प्रारम्भिकसमये गुरु पुनश्च शिष्य एतयोः मध्ये सम्यक् सम्पर्कः भवति, पुनश्च भवति स्मृतिशक्ति अपि प्रखर भवति। यतोहि अत्र केवलं श्रुत्वा एव मनसि स्थापनीयम्, अतः स्मृतिशक्ति अपि अस्माकं प्रखरा भवति एव। एतद् भवति किम्, अस्माकं गुणद्वयं, द्वितीयं गुणम् इति वयमपि वक्तुमपि शक्नुमः एव। परवर्ती समये किं भवति, छात्रः अपि शास्त्रार्थम् अपि सम्यक् भवति, सुदृढः भवति, सक्षमः भवति। यतोहि सः अत्र किं करोति, केवलम् अध्ययनमेव तस्य कार्यं भवति। अध्ययनेन सह तस्य किं भवति, यत्किमपि अध्ययनं करोति तत्सर्वमपि तस्य मनसि स्थापनीयम् इति भवति। अतः सः शास्त्रार्थमपि सुदृढः भवति। यत्किमपि सः अधीतवान् तत्सर्वं किं मौखिकरूपेण सः अधीतवान्, अतः सः शास्त्रार्थमपि सम्यक् सुदृढोऽपि भवति एव। व्याकरणस्य सूत्रस्य शब्दरूपस्य धातुरूपस्य इत्यादीनाम् अभ्यासाय पर्याप्तः समयः लभ्यते। यतोहि किं भवति, अत्र सूत्राणां रटनाय अपि सम्यक् रूपेण समयः अपि लभ्यते। व्याकरणसूत्रं भवतु, शब्दरूपाणां धातुरूपाणाम् इत्यादीनाम् अपि अभ्यासमपि सः पर्याप्तसमयं प्राप्नोति एव। पुनश्च व्याकरणे ये खलु के शब्दाः सन्ति, व्याकरणनियमानुसारं ये शब्दाः सन्ति, तान् शब्दान् अपि सम्यक् रूपेण वाक्येषु अपि व्यवहारं कर्तुमपि सः समर्थः भवति। यतोहि सः सर्वं जानाति एव कुत्र कस्य सूत्रस्य प्रयोगो भवति एव। पुनश्च भारतीयसंस्कृतेः अपि सः संरक्षणार्थमपि सफलः भवति। अतः एते केचन किं भवन्ति, तस्य गुणाः सन्ति एव। इदानीं तत्र के दोषाः सन्ति, तान् दोषान् इदानीं चर्चां कुर्मः एव। तद् PDF यदा भवन्तः प्राप्स्यन्ते तद् PDF मध्ये एतत् सर्वमेव लभ्यते एव, अतः तद् चिन्ता न करोतु एव, PDF तु भवन्तः प्राप्स्यन्ते एव। दोषेषु आगच्छति एव एषा पद्धतिः मनोवैज्ञानिकसिद्धान्तानां विरोधे अस्ति। यदस्माकं मनोविज्ञाने किम् अस्ति न, मनोविज्ञानं रुचेः सिद्धान्तः भवति, पुनश्च सूक्ष्मतः स्थूलं प्रति, एतत् सर्वं क्षम्यतां, स्थूलतः सूक्ष्मं प्रति एवं यत्किमपि अस्माकं मनोविज्ञानदृष्ट्या सन्ति तेषां विरुद्धे एव एतद् गच्छति। मनोविज्ञानसिद्धान्तानां विरुद्धे एव एतत् भवति। पुनश्च भवति सम्पूर्णं शिक्षणं विषयकेन्द्रिकम् अस्ति। अत्र पद्धतिमध्ये किं वदति सः न, यदस्माकं पाठशालापद्धतिः अस्ति, पाठशालापद्धतिः किम् अस्ति, अस्माकं सम्पूर्णरूपेण विषयकेन्द्रिकम् अस्ति। अत्र अन्यविषयं प्रति शिक्षकः न गच्छति एव, अतः एतद् एषः एकः दोषः भवति एव। अर्थात् यः विषयः सः पाठयति तस्मिन् विषये एव सः भवति, अपरं विषयं प्रति एव न गच्छति। किन्तु अस्माकं शिक्षणलक्ष्यं किं भवति, यदि भवन्तः
जलस्य महत्त्वविषये पाठयन्ति विज्ञाने अपि भवतु तथापि भवन्तः तत्र किं करिष्यन्ति विज्ञाने यदि भवन्तः यदा पाठयन्ति तस्मिन् समये भवन्तः पर्यावरणेन सह जलस्य कथं महत्त्वं भवति तदपि भवन्तः किञ्चित् तत्र योजनीयं भवति किन्तु तद् सर्वम् अत्र न भवत्येव। अतः सम्पूर्णविषयकेन्द्रिकमेव भवति। परवर्ती समये वदति किं पश्यन्तु नाम परवर्ती समये वदति सर्वदा व्याकरणपाठाः भवन्ति चेत् अध्यापनस्य एकरसता भवति। सर्वदा एव अत्र किं यदि व्याकरणं वयं पाठयामः स सूत्रं रटित्वा अन्तिमे स विरक्तभावं दर्शयति एव। छात्राणां शारीरिक मानसिक सामाजिक च विकासं स्थगितं भवति। यतोहि छात्राः केवलं रटनकार्येषु एव सर्वदा लग्नाः भवन्ति। अतः छात्राणां शारीरिक मानसिक क्षेत्रे अपि तथा विकासः अपि न भवति एव। परवर्ती समये वदति छात्राणां ज्ञानं केवल एकस्मिन् क्षेत्रे एव सीमितं भवति। एतदपि सत्यं भवति यतोहि सः यत्र किं करोति छात्रः तदेव विषयमेव सर्वदा रटनम् इत्यादिकं कारयति। अतः छात्रस्य अपि ज्ञानग्रहणमपि एकस्मिन् क्षेत्रे एव सीमितः एव भवति एव। व्यावहारिकज्ञानमपि न लभ्यते एतदपि सत्यमस्ति। स व्यावहारिकज्ञानमपि न प्राप्नोति केवलं श्रुत्वा एव विषयं स्मरणे स्थापयति। अतः तस्य व्यवहारः कथं करणीयं तदपि सः न जानाति। यथा इदानीं भवन्तः यदि एकं यदि शब्दमपि पाठयन्ति तस्य प्रयोगः कथं करणीयः तदपि बोधनीयः भवति किन्तु तत्र तथा व्यवस्था न भवति एव। अतः छात्राणां ज्ञानं किं भवति एकस्मिन् क्षेत्रे एव सीमितं भवति। व्यवहारज्ञानम् अपि सः न प्राप्नोति। यथा जलम् इति बिन्दुं सः शिक्षकः पाठयति किन्तु जलस्य महत्त्वम् अपि सः पाठयति किन्तु प्रयोगं सः न दर्शयति। अतः तस्य तत्र किं भवति व्यवहारज्ञानं सः न प्राप्नोति। केवलं मौखिककौशलस्य अधिकं विकासः भवति। अन्यकौशलाः उपेक्षिताः भवन्ति। अत्र श्रवणकौशलस्य विकासः भवति। मुख्यतः केवलं शिक्षकः वदति सः शृणोति। अतः अत्र श्रवणकौशलस्य विकासः भवति। अन्यकौशलानां विकासः एव न भवति। अतः एषः अपि एकः किं भवति एषः अपि एकः दोषः भवति एव। पुनश्च अस्ति पश्यन्तु इतोपि किं वदति नाम अन्यकौशलानि उपेक्षिताः भवन्ति। यथा अन्यानि कौशलानि केवलं श्रवणकौशलस्य विकासः भवति चेत् भाषणकौशलं भवतु पठनकौशलं लेखनकौशलम् एतेषां कौशलानामेव किं भवति तत्र अधोगतिं गच्छति एव। इदानीं निष्कर्षरूपेण यत् किं वयम् अधीतवन्तः तस्य निष्कर्षरूपेण एकं सामान्यरूपेण पश्याम्येव। पद्धत्यां श्रवणमननद्वारा कण्ठस्थीकरणे बलं भवति। एतत्तु वयं ज्ञातवन्तः। अत्र किं भवति केवलं श्रवणं पुनश्च मननं। मननम् इत्युक्ते चिन्तनं। तेन एव किं विषयस्य कण्ठस्थीकरणं भवति एव। तेन विना अन्य किमपि विकल्पः एव नास्ति। पद्धतेः दोषाः सन्ति यद् एषः शिक्षकः आधारितः अस्ति। यद् अन्य पद्धतिमध्ये किं भवति शिक्षकः छात्रैः सह चर्चां कृत्वा पाठयति किन्तु अत्र किम् अस्ति साक्षात् शिक्षकः आधारितः। शिक्षकः कक्षां प्रति आगत्य तत्र भाषणं दत्वा एव गमिष्यति अथवा यत् किमपि वदनीयम् अस्ति तत् सर्वम् उक्त्वा एव गमिष्यति। सम्पूर्ण कक्षा एव तस्य अधीने भवति। तेन छात्राणां मानसिकविकासः न भवति। छात्रः स्वकीयविकासं कर्तुं न अर्हति। अतः एषा अपि शिक्षकाधारिता अपि एका समस्या भवति एव। छात्रे न्यूनं ध्यानं भवति कण्ठस्थीकरणे च अधिकं बलं भवति। सः अपि किं करोति छात्राः यथा कण्ठस्थीकरणं करिष्यन्ति तदर्थं सः एव प्रयत्नरतः भवति। न तु तदर्थं भवति छात्रः कथम् एतं विषयं तस्य अवबोधनं भविष्यति तदर्थं सः किं न करोति चिन्तनमेव न करोति। पद्धत्या शिक्षणस्य चतुर्णां कौशलानां मध्ये कौशलं केवलं द्वौ कौशलौ श्रवणे पठने च बलं ददाति। यद्यपि अस्माकं किं भवति चत्वारि कौशलानि सन्ति श्रवणं भाषणं पाठनं लेखनं तथापि अत्र किं वदति सः यद्यपि चतुर्णां कौशलानि चत्वारि कौशलानि सन्ति तथापि तत्र कौशलद्वयं केवलं किमस्ति श्रवणं पुनश्च पठनम् एतयोः मध्ये एव अधिकं ध्यानं गच्छति। अतः एषा किं भवति एका अमनोविज्ञानी पद्धतिः इति वक्तुं शक्नुमः एव। मित्राणि एतदपि अद्यतनसत्रमासीत् यत्र वयं पाठशालापद्धतिसम्पर्के सम्यक् रूपेण चर्चां कृतवन्तः। पुनश्च अग्रिमसमयेषु मिलामः तत्र इतोपि एकां नूतनं पद्धतिमपि चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं वदतु संस्कृतं वन्दे मातरं। धन्यवादः मित्राणि। नमस्कारः। शुभसन्ध्या शुभरात्रि।